वसुदेवसुतं देवं कंसचाणो रमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं। अथ ज्ञानयोगो नाम षष्ठोऽध्यायः। श्री भगवान उवाच, अनाशित कर्म फलम् कार्यं कर्म करोति यः संन्यासी च योगी च न निरग्निर्न चाक्रियः। यं संन्यासमिति प्रागुः योगं तं विद्धि पाण्डव न ह्यसंन्यस्तसंकल्प योगी भवति कश्चन। आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमकारणमुच्यते। यदाग्नेन्द्रियार्थेषु न कर्म स्वनुषज्यते सर्वसंकल्पसन्न्यासे योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मना बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनार्जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मनः प्रजान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः। ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रिय युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चन। सुकृन्मित्रार्युदासीन मध्यस्थद्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगे युञ्जे तदतम् आत्मानं रहसे स्थितः एकाकी यदचित्तात्मा निराशीरपरिग्रह। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मना नात्युच्छ्रितं नातिनीचं शैलाजनकुशोत्तरम्। तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जत् योगमात्मविशुद्धये। समं कायशिरो ग्रीव धारयन् तलं स्थिरा तं प्रेक्षनासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगदभे ब्रह्मचारिव्रते स्थितः मनः संयम्यमचित्तो युक्त आसीतमत्परः। युञ्जन्नेवं सदात्मानं योगीनियतमासः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति। नात्यष्टदस्तु योगोस्ते न चैकान्तमनश्नदः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्तारविहारस्य
युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनयतं चित्तं आत्मन्येवावतिष्ठते निःस्पृह सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्तो निङ्गते सोपमा स्मृता योगिनो यदा चेत्तस्य युञ्जतो योगमात्मना यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत् बुद्धिग्राह्यमतीन्द्रियम् एति यत्र न चैवायं स्थितश्चलति तत्त्वतः यल्लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगं योगसङ्गितं तनिश्चयेन योक्तव्य योगो निर्गुणचेतसा सङ्कल्पप्रभवान् कामं त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमे बुद्ध्या धृतिगृहीतया आत्मसंस्थं मन कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरते मनश्चञ्चलमस्थिरं ततस्ततो नियम्येद आत्मन्येव वशन्नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगे विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्तमात्मानं सर्वभूतानि चात्मने ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वञ्च मयि पश्यते तस्याहं न प्रणश्यामि सतमेन प्रणश्यते सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मदः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं चञ्चलं मे मनः कृष्ण प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो
ग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्रापयति मे मते वश्यात्मना तु यदता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयते श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छतु कच्छिन्नो भयविभ्रष्ट छिन्नाभ्रमिव नश्यते अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपते एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः अनन्य संशयस्यास्य चेतान शिवपद्यते श्रीभगवानुवाच पात नैवेकनामुत्र विनाशस्तस्य विद्यते नैकल्याणकृत् कश्चित् दुर्गतिं तदगच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः ऋषीणां श्रीमताङ्गे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदि दृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेकं तदसे च ततो भूयः संसिद्धौ पूर्णन्दन पूर्वाभ्यासेन तेनैव क्रियते यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मादि वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध कीर्षः अनेकजन्म संसिद्धः ततो याति पराङ्गतिम् तपस्विभ्योऽधिको योगे ज्ञानेभ्योऽपि मतोऽधिकः कर्मेभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ध्यानयोगो नाम षष्ठोऽध्यायः वसुदेवसुतं देवं हंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् हरि ओं तत्सत् श्रीकृष्णार्पणमस्तु श्रीरामकृष्णार्पणमस्तु।